देव्यै महादेव्यै शिवायै शतं नमः। नमः प्रकृत्यै भद्रायै नियतः पुनतास्मदाम् रुद्रायै नमो नित्यायै गौर्जितात्मै नमो नमः। ज्योत्स्नायै चन्द्ररूपिण्यै सुखायै शतं नमः। कल्याणै पुनताविद्यै सिद्ध्यै कुर्मो नमो नमः। नैऋत्येन भूभृतां लक्षणै सर्वार्णैते नमो नमः। दुर्गा वै दुर्गोपारा वै सारा वै सर्वकारिण्यै ख्यात्यै तथैव कृष्णा वै धूम्रा वै सदतं नमः। भूति सौमातिरुद्रा वै नेता तस्मै नमो नमः। नमो जगत्प्रतिष्ठा वै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायिति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतोनित्यविधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्फुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेश्वर्या भूतेषु सर्वतस्यै व्याप्तिदेव्यै नमो नमः। शीतेरूपेण या कृष्णन्नुमेता बप्पास्थिता जगत् नमस्तस्यै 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 नमो नमः।